सान्द्रानन्दतनो हरे ननु पुरा देव असुरे संगरे त्वद् कृता अभि कर्मशेषवशदः ये ते न याधा गतिम् तेषां भूदल जन्मनां दितिभुवां भारेण दूरार्दिधा भूमिः प्राप विरिञ्जम् आश्रितपदं देवैः पुरा एव आगतैः सान्द्रानन्दतनो हरे ननु पुरा दैवासुरे संगरे त्वत्कृता अपि कर्मशेषवशदो एतेन याता गतिम् तेषां भूदलजन्मनां दितिभुवां भारेण धूरार्दिता भूमि प्राभविरिञ्जमाश्रितपदं देवै पुरैवागतैः हा हा दुर्जनभूरिभारमदिदां पादोनिधौ पादुकाम् एदां पालय हन्त मे विवशदां सम्पृच्छ देवानिमान् इत्यादि प्रजुर प्रलाभ विवशाम् आलोक्य दातामहीं देवानां वदनानि वीक्ष्य परिदः दद्यौ भवन्तं हरे हा हा दुर्जनभूरिभारमदिदां पादोनिधौ पादुकाम् एदां पालय हन्त मे विवशदां सम्पृच्छ देवानिमान् इत्यादि प्रजुर प्रलाभ विवशाम् आलोक्य दातामहीं देवानां वदनानि वीक्ष्य परिदो दद्यौ भवन्तं हरे ऊजे च अम्बुज भूः अमून् अयि सुराः सत्यं दरिद्र्या वजः ननु अस्या भवदां च रक्षण विदौ दक्षः हि लक्ष्मीपतिः ऊजे जाम्बुजभूरमूनयिसुरा सत्यं दरिद्र्या वजो नन्वस्या भवदां च रक्षणविदौ दक्षो हि लक्ष्मीपदी सर्वे शर्ववभुर सरा वयम् इदः गत्वा पयोवारिधिं नत्वा तं स्तुमहे जवाद् इति ययुः सागं तव आकेतनम् सर्वे शर्वपुरःसरा वयमिदो गत्वा पयोवारिधिं नत्वा तं स्तुमहे जवादिति ययो सागं तवाकेतनम् ऊजे चाम्बुजभूरमूनयिसुरा सत्यं दरिद्र्या वजो नन्वस्या भवदां च रक्षणविदौ दक्षो हि लक्ष्मीपदी सर्वे शर्वपुरःसरा वयमिदो गत्वा पयोवारिधिं नत्वा तं स्तुमहे जवादिति ययो सागं तवाकेतनम् ते
मुग्धानिलशाली दुग्धजलदेः तीरं गदाः सङ्गदाः यावद् त्वद् पद चिन्तनैकमनसः तावद् सः पादोजभूः ते मुग्धानिलशाली दुग्धजलदे तीरं गदा सङ्गदा यावत् त्वत्पदचिन्तनैकमनस तावत् स पादोजभूः त्वद् वाजं हृदये निशम्य सकलान् आनन्दयन् ऊजिवान् आख्यातः परमात्मना स्वयम् अहं वाक्यं तद् आकर्ण्यताम् त्वद्वाजं हृदये निशम्य सकलान् आनन्दयन्नूजिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तद्वाकर्ण्यताम् ते मुग्धानिलशाली दुग्धजलदे तीरं गदा सङ्गदा यावत् त्वत्पदचिन्तनैकमनसा तावत् स पादोजभूः त्वद्वाजं हृदये निशम्य सकलान् आनन्दयन्नूजिवान् आख्यातः परमात्मना स्वयमहं वाक्यं तदाकर्ण्यताम् जाने दीनदशाम् अहं दिविषदां भूमेः च भीमैः नृपैः तद् क्षेभाय भवामि यादवकुले सह अहं समग्रात्मना जाने दीनदशामहं दिविषदां भूमेश्च भीमै नृपै तच्छेवाय भवामि यादवकुले सोऽहं समग्रात्मना देवाः वृष्णिकुले भवन्तु कलया देवाङ्गना च अवनौ मल्सेवार्थम् इति त्वदीयवचनं पादोजभूः ऊजिवान् देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मल्सेवार्थमिति त्वदीयवचनं पादोजभूजिवान् जाने दीनदशामहं दिविषदां भूमेश्च भीमै नृपै तच्छेवाय भवामि यादवकुले सोऽहं समग्रात्मना देवा वृष्णिकुले भवन्तु कलया देवाङ्गनाश्चावनौ मल्सेवार्थमिति त्वदीयवचनं पादोजभूजिवान् श्रुत्वा कर्णरसायनं तव वचः सर्वेषु निर्वापित स्वान्देषु स्वान्देष्वीश गदेषु तावद कृपापीयूष तृप्तात्मसु पीयूष तृप्तात्मसु श्रुत्वा कर्णरसायनं तव वच सर्वेषु निर्वापित स्वान्देष्वीश गदेषु तावद
कृपापीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवद् सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनाम् उदवहद् राजा सह शूरात्मजः विख्याते मधुरापुरे किल भवत् सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनामुदवहत् राजा सशूरात्मज श्रुत्वा कर्णरसायनं तव वज सर्वेषु निर्वापित स्वान्द्वेषेशगदेषु तावगकृपापीयूषतृप्तात्मसु विख्याते मधुरापुरे किल भवत् सान्निध्यपुण्योत्तरे धन्यां देवकनन्दनामुदवहत् राजा सशूरात्मज उद्वाहावसितौ तदीय सहजः कंसः अद सम्मानयन् एदौ सूदतया गदः पदि रथे व्योमोत्तया त्वद् गिरा उद्वाहावसितौ तदीय सहज कंसोद सम्मानयन् एदौ सूदतया गद पदिरथे व्योमोत्तया त्वद्गिरा अस्याः त्वाम् अतिदुष्टम् अष्टमसुतः हन्ता इति हन्त ईरिदः सन्द्रासाद् सः तु हन्तुम् अन्तिगगदां तन्वीं कृपाणीम् अधाद अस्यास्त्वामधिदुष्टमष्टमसुतो हन्तेदि हन्तेरिद सन्द्रासा सदु हन्तुमन्दिगगदां तन्वीं कृपाणीमदाद उद्वाहावसितौ तदीय सहज कंसो अधः सम्मानयन् एदौ सूदतया गद पतिरथे व्योमोत्तया त्वद्गिरा अस्यास्त्वाम् अधिदुष्टम् अष्टमसुतो हन्तेदि हन्तेरिद सन्द्रासा सदु हन्तुम् अन्तिगगदां तन्वीं कृपाणीमदाद गृह्णानः चिगुरेषु तां गलमदिः शौरेः चिरं सान्त्वनैः नो मुञ्चन् पुनः आत्मजार्पणगिरा प्रीदः अद यादः गृहान् गृह्णानच्चिगुरेषु तां गलमदे शौरेश्चिरं सान्त्वनै नो मुञ्चन् पुनरात्मजार्पणगिरा प्रीदोदयादो गृहान् आद्यं त्वत्सहजं तद अर्पितम् अपि स्नेहेन न अहन् असौ दुष्टानाम् अपि देव पुष्टकरुणा दृष्टा हि तीः एकदा आद्यं तुल्सहजं तदार्पितमपि
स्नेहेन नाहन्नसौ दुष्टानामभिदेवपोष्टकरुणा दृष्टा हि एकदा गृह्णानच्चिगुरेषु दाम्दलमदे शौरेश्चिरं सान्त्वनै नो मुञ्जन् पुनरात्मजार्पणगिरा प्रीदोदयादो गृहान् आद्यं तुल्सहजं तदार्पितमपि स्नेहेन नाहन्नसौ दुष्टानामभिदेवपोष्टकरुणा दृष्टा हि एकदा तावद् त्वन्मनसा एव नारदमुनिः प्रोजे सः भोजेश्वरं यूयं ननु असुराः सुराः च यादवः जानासि किं न प्रभो तावत्त्वन्मनसैव नारदमुनि प्रोजे स भोजेश्वरम् यूयं नन्वसुरासुराश्च यदवो जानासि किं न प्रभो मायावी सः हरिः भवद् वदकृते भावी सुरप्रार्थनाद् इति आकर्ण्य यदून् अधूधुनद् असौ शौरेः च सूनून् अहन् मायावी सहरिर्भवत् वदकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदून् अधूधुनदसौ शौरेश्च सूनूनहन् तावत्त्वन्मनसैव नारदमुनि प्रोजे स भोजेश्वरम् यूयं नन्वसुरासुराश्च यदवो जानासि किं न प्रभो मायावी सहरिर्भवद्वदकृते भावी सुरप्रार्थनात् इत्याकर्ण्य यदूनधूधुनदसौ शौरेश्च सूनूनहन् प्राप्ते सप्तम गर्भदाम् अहिपदौ त्वद् प्रेरणाद् मायया नीते माधव रोहिणीं त्वम् अभि भोः सच्चिद् सुगैग आत्मगः प्राप्ते सप्तमगर्भदामहिपदौ त्वत्प्रेरणात्मायया नीते माधवरोहिणीं त्वमभिभो सच्चित्सुगैगात्मग देवक्या जठरं विवेशिद विभो संस्तूयमानः सुरैः सह त्वं कृष्ण विधूय रोगपडलीं भक्तिं परां देहि मे देवक्या जडरं विवेशिद विभो संस्तूयमानः सुरैः
सत्त्वं कृष्ण विधूय रोगपडले भक्तिं परां देहि मे प्राप्ते सप्तमगर्भधामहिपदौ त्वत्प्रेरणात्मायया नीते माधवरोहिणीं त्वमभिभो सच्चित्सुगैगात्मग देवक्या जडरं विवेशितविभा संस्तूयमानः सुरैः सत्त्वं कृष्ण विधूय रोगपडले भक्तिं परां देहि मे